श्री महालक्ष्मी स्तोत्रम्। ध्यानम्। सहस्रदलपद्मस्थकर्णिकावासिनीं पराम् शरत्पार्वणकोटीन्दुप्रभामृष्टिकरां पराम् स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां तप्तकाञ्चननिभशोभां देवीं मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससां ईषद्धास्यां प्रसन्नास्यां शश्वत्सुस्थिर यौवनाम् सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभाम् इति ध्यानम्। नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्या लक्ष्मीः क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहीणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकम् जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनन्धस्तु स च जीवति दैवतः
त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विश्रामं देहि मह्यं सनातनी अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितम् प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्ता च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणनाम साश्रुनेत्रो मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारम् सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहराम् केशवाय ददौ लक्ष्मीः सन्तुष्टासुर संसदि ययुर्देवाश्च सन्तुष्टाः स्वं स्थानं च नारद देवी ययो हरे स्थानं हृष्टा क्षीरोदशायिनी ययतुश्चैव स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषन्तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेद् राजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम् सिद्धस्तोत्रं यदि पठेन् मासमेकं च सन्ततम् महासुखी च राजेन्द्रो भविष्यति न संशयः। इति श्री देवी भागवत अंतर्गत महालक्ष्मी स्तोत्रम् संपूर्णम्।